सिद्धेभ्यः श्री वीतरागाय नमः। ओम नमो अरहते भगवते श्रीमती पास्थितंग्रह द्वादशगण प्रवेशता है शुक्ल ध्यान पवित्राय सर्वज्ञ संबे सिद्धावत परमात्मने परम सुखाय त्रिलोक मही व्याप्ता है अनंत संसार परिमर्दना है अनंत रचना अनंत ज्ञान है अनंत सुख है अनंत वीर्य त्रिलोक भूषण है सत्य ज्ञान है सत्य ब्रह्मण धरणन प्रणाम मंडमंडता है ऋषि यार का श्राव श्राव का प्रभु सिद्ध संग पसरण नसना घाति करो नसना घाति करो नसना अपवादम छिन छिन देव रत्तम अतिकामम प्रतिकामम सर्वगोकुलनंदनम सग्राम नगर खेर करुण मठ पतन सम्मानंदनम सर्वलोकानंदनम सर्वदेशानंदनम सर्वयजमानंदनम सर्वं दुःखहन्धयते पशपश कीटं कीटं शीघ्रं शीघ्रं यत् सुखं तसुलेखे सुव्याधि व्यसन वर्जितम् अविहं क्षेममारोग्यं सुस्थिरस्थो विधेति श्यमस्तु। कुलगोत्रधानदानं चंद्रप्रवंश पूज्यमल्लिनाथ वर्धमान पुष्पदन सीतानाथ मुनि सुविदनाथ नेमिनाथ वासनाथ परमासी शांतिस्तु शिवमस्तु। श्री मान गौरव जैन जी, रजनी जैन जी, मेरी जैन जी, सकल यात्रा हेतु शांतिधारा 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 संकल्प जी, अभिषेक जी, रिंकी जी, मंजू जी, सविता जी, सुनीता जी, समस्त संस्थान आवेदन परिवार समस्त ज्ञानधन गुरुकुल परिवार से व्याधिम दिनंतु व्याधिम दिनंतु व्याधिम दिनंतु सर्व शांतिम कुरु कुरु तुष्टिम कुरु कुरु पुष्टिम कुरु कुरु स्वाहा स्वाहा स्वाहा। शांति शिरोग्रत जिनेश्वर शासिनानां शांति निरंतर तपो भवे भावितानां शांति कसाय जय जुम्बित विमानां शांति स्वभाव महिमानमुपगतानां सम्पूजिकानां प्रतिपालकानां यतेन्द्र सामान्य तपोधनानां देशैष्टि पुरुषुराङ्गा करोतु शान्ति भगवजिनेन्द्रं करोतु शान्ति भगवजिनेन्द्रं करोतु शान्ति भगवजिनेन्द्रं।